ଟିକେ ଦକ୍ଷିଣ ଦ୍ୱାର ପଶ୍ଚିମ ଦ୍ୱାର କୁହନ୍ତୁ ମହାପାତ୍ର ଯେତେବେଳେ ପର୍ଯ୍ୟନ୍ତ ଆପଣଙ୍କୁ ଆଦେଶ ନ ମିଳିଛି ଏସି ସାହେବ କିମ୍ବା କଣ୍ଟ୍ରୋଲ ରୁମ୍ ସେପର୍ଯ୍ୟନ୍ତ ଆପଣ ଛାଡ଼ି ଆଜ୍ଞା ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ ହରି ହରି ବୋଲ ହରି ହରି ବୋଲ। हरि बोला हरि हरि बोला हरि हरि बोला। अतः पंचदशाध्याय श्री भगवान उवाच ऋतमूलमर्धशाखामस्य तत्रारुराव्ययम् छन्दांसि यस्य पर्णानि यस्तवेद स वेदवित् अदुर्चादुपसुता तस्य शाखा गुणा प्रवृदा विषया प्रबाला अधश्च मूलानि निसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमसह्य तथोपलभ्यते नातनुचार्जुन च सम्प्रतिष्ठा अस्य तथमेन सुविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा तत्पथः तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ते भूयः तमेव चाद्य पुरुषः प्रपद्ये यथा प्रभृति वसुता पुराणी निर्माणमोहजितसङ्गदोषाध्यत्वं नित्याविनिरोधकामः द्वन्द्वे विमुक्ते सुखदुःखसङ्गे गच्छन्त मूढापदमं तत् न तत् भासयते सूर्य न शशाङ्करपावक यद गत्वा न निवर्तन्ते तद्धामं परमं मम त्वमेवांसि जीवलोके जीवभूता सनातन मनसष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं च वाप्नोति यच्छा विक्रमातीश्वर ब्रूहि दैतानि संजान्ति वायुर्गन्धानि वासयात् श्रोतं चक्षुरसनं च रसनं घ्राणमेव च यदादित्यं गतं तेजं जगत् भासयतेऽखिलम् छिद्रमसि यदाग्नो तद्दाजो विद्धि मामकाम् गमाविश्य च भूतानि धारयाम्यामोजसा पुष्पकानि हरि बोला हरि हरि बोला हरि हरि बोला। परमात्मा किदाहृतम् लोकत्रयमाविश्यं विवर्तव्य ईश्वर यस्मादक्षरमतोऽपि खरदापि च तमः अतस्मै लोके च वेदे स प्रथितः पुरुषोत्तमः मामेव सम्मूढो जानाति पुरुषोत्तमः सर्वं विभजन्ति मां सर्वभावेन भारत इति वैहतमं शास्त्रमिदमुक्तं मया नघ।